न हि देहभृता शक्यम् त्यक्तुम् कर्माण्यशेषतः यत्तु कर्मफलत्यागे त्यागीत्यभिधीयते न हि देहभृता शक्यम् त्यक्तुम् कर्माणि

यस्तु कर्म फलत्यागी यस्तु कर्म सत्यागीत्यभिधीयते सत्यागीत्यभिधीयते न हि देहभृता शक्यं त्यक्तुम् कर्माण्यशेषतः न हि देहभृता शक्यन् त्यक्तुम् कर्माण्य यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते <Yampush⁡> न हि देहभृता शक्यं त्यक्तुम् कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते न हि देहमृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते